कर्म सन्न्यासयोगः पञ्चमोऽध्यायः अर्जुन उवाच सन्न्यासम् कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यास कर्मयोगो विशिष्यते ज्ञेयःस नित्यसन्न्यासी यो न द्वेष्टिन काङ्क्षति निर्द्वन्द्वो हि महाभाहो सुखम् बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथग् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्तितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्ये प्राप्यते स्थानम् द्योगैरपि गम्यते एकम् साङ्ख्यम् च योगम् च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः मा योगयुक्तो यो मुनिर्ब्रह्म न चिरेणादिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येतत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्रन् गच्छन् स्वपन् श्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गम् त्यक्त्वा करोति यः लिप्यतेन स पापेन परमपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गम् त्यक्त्वात्मशुद्धये युक्तकर मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापम् न चैव सुकृतम् विभुः अज्ञानेनावृतम् ज्ञानम् तेन मोह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानम् येषाम् नाशितमात्मनः ेषा मानित्यवज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठा सत्वरायणाः गच्छन्त्य पुनरावृत्तिम् याननिर्धूतकल्मषाः विद्याविनयसम् विहस्तिनि शुनि चैवके च पण्डिता समदर्शिनः इहैव तैर्जितः सर्गो येषाम् साम्ये स्थितम् मनः निर्दोषम् हि समम् ब्रह्म ते स्थिताः न प्रहृष्ट प्य नो विजे प्राप्य च प्रियम् मूढो बुद्धिरसम्मूढो ब्रह्म विब्रह्मणि स्थितः बाह्य स्पर्शेष्वसक्तात्मा बिन्दत्यात्मनि यत् सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्वशजाभोगाः भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न ते बुधः शक्नोति हैव यः सोढुम् राक्षरीरविमोक्षणात् कामक्रोरोद्भवम् वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोतरामः तथान्तर्ज्योतिरेवयः स योगी ब्रह्म निर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणम् ऋषयक्षीणकल्मषाः चिह्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्ताः यतीनां यतचेतसाम् अभितो ब्रह्म निर्माणम् वर्तते विदितात्मना स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यते बुद्धिः मुनिर्मोक्षपरायणः विगते चाभयक्रोधो यः सदा मुक्त एव सः भोकारम् यज्ञतपसाम् सर्वलोकमहेश्वरम् सुहृदम् सर्वभूतानाम् ज्ञात्वा माम् शान्तिमृच्छति ओम् दत्सरिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः